Happy Ganesha Chaturthi to everyone. मुदाकरातमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विलासुदेभदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकं। न ते करातिभीकरं नमोदिताकभस्वर नमत्सुरारिनिर्जरं नतातिकापदुर्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं विनन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यगुञ्जरं धरे धरोदरं वरं वरेमवक्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्कनं नमस्कृताङ्क नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभार्जनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं। नितान्तकान्तदन्तकान्तमन्तकान्तकान्त्मजम् अचिन्त्यरूपमन्तहीनमन्तनायकृन्दरं रुधन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततं। महागणेश पञ्चरत्नमाद्वयेन नोन्महं प्रजल्पति प्रभातके हृदि स्मरं गणेश्वरम्। अरोगतामदोषतां सुसाहितीं सुपुत्रतां समायुरष्टमभ्युपैतिमभ्युपैति सुजिरात्। जय गणेश जय गणेश जय गणेश पाहि मां। जय गणेश जय गणेश जय जय गणेश रक्ष माम्। Please like, share and subscribe.